अथ 74तमः सर्गः। तौकबन्धेन तम् मार्गम् पम्पाया दर्शितम् वने आतस्थतुर्दिशम् गृह्य प्रतीचीन्नृवरात्मजौ तौ शैलेष्वाचितानेकान् क्षौद्रपुष्पफलद्रुमान् वीक्षन्तौ जग्मतुर्द्रष्टुम् सुग्रीवम् रामलक्ष्मणौ कृत्वा तु शैलपृष्ठे तु तौ वासम् रघुनन्दनौ पम्पायाः पश्चिमम् तीरम् राघवावुपतस्थतुः तौ पुष्करिण्याः पम्पायास्तीरमासाद्य पश्चिमम् अपश्यताम् ततस्तत्र शबर्या रम्यमाश्रमम् तौ तमाश्रममासाद्य द्रुमैर्बहुभिरावृतम् सुरम्यमभिवीक्षन्तौ शबरीमभ्युपेयतुः तौ दृष्ट्वा तु तदा सिद्धा समुत्थाय कृताञ्जलिः पादौ जग्राह रामस्य लक्ष्मणस्य च धीमतः पाद्यमाचमनीयम् च सर्वम् प्रादाद्यथाविधि तामुवाच ततो रामः श्रमणीम् धर्मसंस्थिता कच्चित्ते निर्जिता विघ्नाः कच्चित्ते वर्धते तपः कच्चित्ते नियतः कोप आहारश्च तपोधने कच्चित्ते नियमाः प्राप्ताः कच्चित्ते मनसः सुखम् कच्चित्ते गुरुशुश्रूषा सफला चारुभाषिणी रामेण तापसी पृष्टा सा सिद्धा सिद्धसम्मता शशंस शबरी वृद्धा रामाय प्रत्यवस्थिता अद्य प्राप्ता तपःसिद्धिस्तव सन्दर्शनान्मया अद्य मे सफलम् जन्म गुरवश्च सुपूजिताः अद्य मे सफलम् तप्तम् स्वर्गश्चैव भविष्यति त्वयि देववरे राम पूजिते पुरुषर्षभा तवाहम् चक्षुषा सौम्यपूता सौम्येन मानदा गमिष्याम्यक्षयाल्लोकाम् त्वत्प्रसादादरिन्दमा चित्रकूटम् त्वयि प्राप्ते विमानैरतुलप्रभैः इतस्ते दिवमारूढायानहम् पर्यचारिषम् तैश्चाहमुक्ता धर्मज्ञैर्महाभागैर्महर्षिभिः आगमिष्यति ते रामः सुपुण्यमिममाश्रमम् स ते प्रतिग्रहीतव्यः सौमित्रिसहितोऽतिथिः तम् च दृष्ट्वा वरान् लोकानक्षयांस्त्वम् गमिष्यसि एवमुक्ता महाभागैस्तदाहम् पुरुषर्षभा मया तु सञ्चितम् वन्यम् विविधम् पुरुषर्षभा तवार्थे पुरुषव्याघ्रपम्पायास्तीरसम्भवम् एवमुक्तः स धर्मात्मा शबर्या शबरीमिदम् राघवः प्राह विज्ञाने ताम् नित्यमबहिष्कृताम् दनोः सकाशात् तत्त्वेन प्रभावन्ते महात्मना श्रुतम् प्रत्यक्षमिच्छामि सन्द्रष्टुम् यदि मन्यसे एतत्त्ववचनम् श्रुत्वा रामभक्तविनिसृतम् शबरी दर्शयामास तावुभौ तद्वनम् महत् पश्य मेघघनप्रख्यम् मृगपक्षसमाकुलम् मतङ्गवनमित्येव विश्रुतम् रघुनन्दन इह ते भावितात्मानो गुरवो मे महाद्युते जुहवाञ्चक्रिरे नीडम् मन्त्रवन्मन्त्रपूजितम् इयम् प्रत्यक्स्थली वेदी यत्र ते मे सुसत्कृताः पुष्पोपहारम् कुर्वन्तः श्रमादुद्वेपिभिः करैः तेषाम् तपः प्रभावेण पश्याद्यापि रघूत्तमा द्योतयन्ती दिशः सर्वाः श्रिया वेद्यतुलप्रभा अशक्नुवद्भिस्तैर्गन्तुमुपवासश्रमालसैः चिन्तितेनागतान् पश्य समेतान् सप्तसागरान् कृताभिषेकैस्तैर्न्यस्तावल्कलाः पादपेष्विह अद्यापि न विशुष्यन्ति प्रदेशे रघुनन्दन देवकार्याणि कुर्वद्भिर्यानीमानि कृतानि वै पुष्पैः कुवलयैः सार्धम् म्लानत्वन्न तु यान्ति वै कृत्स्नम् वनमिदम् दृष्टम् श्रोतव्यम् च श्रुतम् त्वया तदिच्छाम्यभ्यनुज्ञातात्यक्ष्याम्येतत्कलेवरम् तेषामिच्छाम्यहम् गन्तुम् समीपम् भावितात्मना मुनीनामाश्रमो येषामहम् च परिचारिणी धर्मिष्ठम् तु वचः श्रुत्वा राघवः सह लक्ष्मणः
प्रहर्षमतुलम् लेभे आश्चर्यमिति चाब्रवीत् तामुवाच ततो रामः शबरीम् संशितव्रताम् अर्चितोऽहम् त्वया भद्रे गच्छ कामम् यथा सुखम् इत्येवमुक्ता जटिला चीरकृष्णाजिनाम्बरा अनुज्ञाता तु रामेण हुत्वात्मानम् हुताशने ज्वलत्पावकसङ्काशा स्वर्गमेव जगामः दिव्याभरणसंयुक्ता दिव्यमाल्यानुलेपना दिव्याम्बरधरा तत्र बभूव प्रियदर्शना विराजयन्ती तम् देशम् विद्युत्सौदामिनी यथा यत्र ते सुकृतात्मानो विहरन्ति महर्षयः तत्पुण्यम् शबरीस्थानम् जगामात्मसमाधिना इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 74तमः सर्गः।